ତ ହେ ଗାଇସ୍, ପୁଣି ଗୋଟେ ବ୍ଲଗ୍କୁ ସ୍ୱାଗତ କରୁଛି। ମୁଁ ତନ୍ମୟ, ଆପଣମାନେ ଦେଖୁଥିଲେ ତନ୍ମୟ ଓଡ଼ିଆ ବ୍ଲଗ୍। ତ ଗାଇସ୍, ଆଜି ଆପଣମାନେ କ'ଣ ଆଜି ଦିନଟା ଆପଣମାନେ ଜାଣିପାରୁଥିବେ କେଉଁ ଦିନ ଆଜି। ସବୁଠାରୁ ବଡ଼ ଦିନ ଆଜି। ତ ଆଜି ଆମର ଘରେ ବି ଶ୍ରାଦ୍ଧ ହେଉଛି, ତ ବଡ଼ ଦିନ ଶ୍ରାଦ୍ଧ ପଡ଼ୁଛି ଜେଜେମାଆଙ୍କର। ତ ଆପଣମାନେ, ମୁଁ ଆପଣମାନଙ୍କୁ ଦେଖେଇବି କ'ଣ କେମିତି ଶ୍ରାଦ୍ଧ ପିଣ୍ଡ ପଡ଼ୁଛି, ଆପଣମାନେ ଦେଖିବେ। ତ ଭିଡ଼ିଓ ଦେଖିବେ ପୁରା ଫୁଲ୍ ପର୍ଯ୍ୟନ୍ତ, ସ୍କିପ୍ କରିବେନି ବିନା ବି, ପୁରା ଫୁଲ୍ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ। ଭିଡ଼ିଓ ଯଦି ପସନ୍ଦ ଆସିଥାଏ, ଭିଡ଼ିଓକୁ ଲାଇକ୍ କରନ୍ତୁ, ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ। ତ ଚାଲନ୍ତୁ ଯିବା, ଭିଡ଼ିଓକୁ ଦେଖିବା। ତ ଚାଲନ୍ତୁ। 2,000 years later. अविघ्नमस्तु, अविघ्नमस्तु, अविघ्नमस्तु। ॐ गङ्गे च जमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्निधिं मम कुरुक्षेत्र या गङ्गा 72 कीटाणात कुरुक्षेत्र या गङ्गा प्रभास पुष्कराणीं च तानि पुण्यतीर्थानि, एतानि पुण्यतीर्थानि। तस्य आज श्राद्धता मातृपितामही प्रपितामहिनं समस्तर्कवीत श्रद्धात्मक पिण्डदान सङ्कल्पकाले भवन्ति अह गङ्गीम् आवाहयामि। गङ्गाद्या सरित्वत्रागच्छ। ॐ विष्णुर्विष्णुर्विष्णुः। ॐ शुक्लाम्बरं धरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नं प्रशान्तये। स्मृतो सकलकल्याणं मातनं यत्रं जायते पुरुषोत्तमं नित्यं व्रजामि शरणं हरिं शङ्खचक्रगदापाणि द्वारकानिलयाच्युतो गोविन्द पुण्डरीकाक्षं। रक्तविध विशेषण विशिष्टायां शुभ पुण्यं तिथु नावसगोत्र श्रीमान। ଆରେ, ବାପା ନାଁ କ'ଣ ହେଲା କିରେ? ଏ ପୁଅ, ବାପା ନାଁ କ'ଣ ହେଲା? ତ୍ରିଲୋଚନ ରାଉତ। ତ୍ରିଲୋଚନ ବୀରବର୍ମନାଗସୋତ୍ରାସ୍ତସ୍ୟ ଧର୍ମପତ୍ନୀ ଆସିଛନ୍ତି। ନା, ତୁମ ନାଁ ହେଲା ଜାୟାନୀ ବୀରବର୍ମନ୍ୟା ବରଦମ୍ପତ୍ୟସ୍ତସ୍ୟ ମାତୁଃ। ତୁମ ନାଁ କ'ଣ? ମୋ ମା ନା କମଳା। କମଳା ଦେବୀ ନାଁ ମାତୃ ପିତାମହୀ। କମଳା ଶାଶୁ ନାଁ? ଜେମା ନା କଣ? ପଛ ବୋଉର ଜେମା। ମୁଖ ପିଣ୍ଡଦାନ ସଂକଳ୍ପ ମହଂ କରିଷ୍ୟେ। ଢାଳି ଦିଅ। ହାତ ଯୋଡ଼ି ପେଟ ଦିଅ। ॐ जज्जाग्रतो दूरमुदैति दैवं तदुसुतस्य तथैवैति दुरङ्गमं ज्योतिरेषां ज्योतिरेकं तन्मे मनः। शिवसङ्कल्पमस्तु। एषु सङ्कल्पितेषु कर्मणि फलसिद्धिरस्तु। एषु सङ्कल्पितेषु कर्मणि फलसिद्धयः सन्तु। मातुमाग्वादेव्य एषु सङ्कल्पितेषु कर्मणि फलसिद्धिरस्तु। ॐ विष्णोर्भास्वद्गिरिटाङ्गदवलयवळा कल्पहारूतराङ्घ्रीं श्रोणीभूषा सवक्षो मणिमकरमहा कुण्डलां मण्डिताङ्गं हस्तोद्यात् शङ्खचक्राम्बुजगदममलं पीतकुशीयवासं विद्युद्भाससमुद्यादिनकरसदृशं पद्मसंस्थां नमामि। न प्रणाम करो। ॐ नमो भगवति वासुदेवाय नमः। ॐ नमः श्री जगन्नाथाय नमः। ॐ नमो नारायणाय नमो नमः। ॐ श्री विष्णु। ॐ स्वागत सन्नुदेवीरभिष्टरापुभवन्तु सन्तुरभिष्टबन्धुनः। ॐ कालसङ्ग विश्वदवा इदं मत्स्यतं मसितस्मः। ॐ कामसङ्गक विश्वदवा इदं मत्स्यतं मसितस्मः। मातुः इदं मत्स्यतं मसितस्मः। पितामही इदं मत्स्यतं मसितस्मः। प्रपितामही इदं मत्स्यतं मसितस्मः। ॐ स्वागतं वः सुस्वागतम्। अद्य मया श्राद्ध कर्तव्यं तत्रास्मत् मातृपितामही प्रपितामहीनां कृते भवन्वया निमन्त्रणीया निमन्त्रिता स्मः। ॐ आगच्छन्तु महाभागा मातृलोकवरप्रदा ये यत्र विहिता श्राद्धि सावधानं भवन्तु ते। ॐ अक्रोधनिशोच परि सततं ब्रह्मवादिभिः भवितव्य भवद्भिश्च मातृश्च श्राद्धकर्मणि। इदं वः पाद्यमेषु पादार्घ्यमिदं आचम्यं स्वयमाचम्यः। ततः वामजानुभूमं पातयित्वा बाँटमाडी बसमा चाउलो चकडियो। मधुवाचारुतयति मधु खेरन्ति चिन्नवमाधर्म सन्तोषति मधुनोक्तमृतससु मधुमत् पार्थिवं रज मधुदूरस्तनपिताः मधुमान वनस्पति मधुमाङ्गस्तु सूर्यः मादृगाभू भवन्तु नः। मधु मधु मधु। ॐ सप्तव्याधशरण्ये मृगा कलञ्जिरिगिरु चक्रवाक शरद्वीपे हंसा सरसि मानसि दिवि जात कुरुक्षेत्रे ब्राह्मणान् वेदपारगाः प्रस्थिताधिकमध्वानं जीवन्तिभ्यवसिरथः देवताभ्यो मातृभ्यश्च महाजुगीभैव च नमः स्वाहि सदाहि नित्यमेव नमो नमः। वने गृहृतात् पापा गोवर्धनानुपातकात् सर्वे यन्ति परङ्गतिस्तस्य सन्धिं रक्षमि। ସାଙ୍ଗରୁ। देवताभ्यो मातृभ्यश्च महाजुगी पिण्डधर देवताभ्यो मातृभ्यश्च महाजुगी नमः स्वाहा। यहाँ देवताभ्यो मातृभ्यश्च महाजुगी नमः स्वाहा। नमः स्वाहा सदाय नित्यमेव नमो नमः सदाय सप्नस्तुभ्यं लेपभागं सदा। ଅଳ୍ପ ଟିକେ ଦିଅ। ମାତୁ ହୋ, ବୋଉ ନା, ଶାଶୁ ନା ହେଲା। ମା। ତୋ ମା ନା କଣ? କମଳି ଦେବ। କମଳି ଦେବୀ ମା, ତୁମ ଶାଶୁ ନା କମଳି ତ? କମଳି ଦେବୀ ନାମ ଈଶପନସ୍ତୁଭ୍ୟಂ ସଦା ଈଶପନସ୍ତୁଭ୍ୟಂ ଲେପଭାଗಂ ସଦା। ତାପରେ ତାକୁ ଟିକେ ଦିଅ। କମଳି ଶାଶୁ ନା ହେଲା କଣ? ବେଲି। ବେଲି ଦେବୀ ନାମ ଈଶପନସ୍ତୁଭ୍ୟಂ ସଦା ଈଶପନସ୍ତୁଭ୍ୟಂ ଲେପଭାଗಂ ସଦା ପିଣ୍ଡ ପରିକୁଶାଗ୍ରେ ଉଦକಂ ସମର୍ପୟାମି ସଦା। ବେଲି ଶାଶୁ ନା କଣ? ତୁଳସୀ ଦେବୀ ନାମ ଈଶପନସ୍ତୁଭ୍ୟಂ ସଦା ଈଶପନସ୍ତୁଭ୍ୟಂ ଲେପଭାଗಂ ସଦା ପିଣ୍ଡ ପରିକୁଶାଗ୍ରେ ଉଦକಂ ସଦା।